గురుభ్యో నమ శ్రీమాన్ వేదాంతాచార్య వేదాంతచార్యవర్యో మే సన్నిదత్ం సదా హృది श्रीवत्सचिन्नमिश्रेभ्यो नम उक्तिमधीमहे यदुक्तयस्त्रैकण्ठे यान्ति मङ्गलसूत्रतां स्वस्ति श्रीदिशतादशेषजगतां सर्गोपसर्गस्थितिः स्वर्गं दुर्गतिमापवर्गिकपदं सर्वाञ्च हरिः यस्या वीक्ष्यमुखं तदिङ्गितपरदिनो विधत्ते किलं क्रीडेयं खलु नान्यतस्य रसदा स्यादैकरस्यातया हे श्रीदेवि समस्तलोकजननीं त्वां स्तोतुमीहामहे युक्तां भावय भारतीं प्रगुणया प्रेमप्रधानां धियम् भक्तिं वन्दय नन्दय स्त्रितमिमं दासम् जनम् तावकम् लक्ष्याम् लक्ष्मिकटाक्षवीचिविश्रुते तेष्यामचामी वयं सोत्रम् नाम किमामनन्ति कवयो यद्यन्यदीयन् गुणान् अन्यत्र त्वसतो धिरोप्यपणितिस्सा तर्हि वन्द्या त्वयि सम्यक् सत्यगुणाभिवर्णनमतो ब्रूयः कथं तादृशी वाग्वाचस्पतिनापि शक्यरचना त्वत्सद्गुणार्णो निधौ ये वाचां मनसां च दुर्ग्रहतया ख्याता गुणस्तावकाः तानेव प्रतिसाम्बुजिह्वमुदिता हैमामिका भारती हास्यं तत् तु न मन मन्महे न हि चकोरेकालां चन्द्रिकां ज्ञालम् पातुमिति प्रगृह्य रसनामासीत सत्यां तृशी क्षोदीयानपि दुष्टबुद्धिरपि निस्नेहोऽप्यनीहोऽपि ते कीर्तिं देवि लिहन्नहं न चिबिभेमि अग्नो न जिह्रेमि च चा। दुष्येत्सा तु न तावता न हि लीढापि भागीरति दुष्येष्वापि न लज्जते न च बिभेति आर्तिस्तु सम्येच्छुनः ऐश्वर्यं <coughs> महदेववाल्पमतव दृश्येत पुंसामि यत् तल्लक्ष्म्या समुद्दीक्षण तव यत सार्वत्रिकं वर्तते तेनैतेन न विस्मये महि जगन्नातोपि नारायणः धन्या मन्यतैक्षणात् तव यतः स्वात्मानम् आत्मेश्वरः ऐश्वर्यं यदशेषिपुंस यदिदं रूपं यच्च हि मङ्गलं किमपि यल्लोके सदित्युच्यते तत्सर्वं तदधीनमेव यदतः श्रीरित्यभेदेन वा यद्वा श्रीमदितीदृशेन वचसा देवी प्रतामश्नुते देवी हरिणा नापि त्वया ज्ञायते यद्याप्येवमतापि नैव युवयो सर्वाज्ञता हीयते यन्नास्त्येव अनुगुणां सर्वज्ञता या विदुः व्योमाम्बोजमिदन्तया किलविदन् यमित्युच्यते लोके तारतम्यं, यस्या प्रसादपरिणाममुदाहरन्ती सा भारती भगवती तु यदीयदासी तां देवदेव महिषीं श्रियमाश्रयामः यस्या कटाक्षमृदुवीक्षणदीक्षणेन सद्यः समुल्लसितपल्लवमुल्ललास विश्वं विपर्यय समुत्तविपर्ययं प्राख तां देवदेवमहिषीं श्रियमाश्रयामः यहाँ कटाक्षवीक्षा क्षणक्ष लक्षिता महेशा स्यु श्रीरंगराज महिषी सा वीक्षताटाक्षवीक्षा क्षणक्ष लक्षिता महेशा स्यु श्रीरंगराज महिषी साम लक्ष्मी अर्वांचो यद सरसीजद्रीत पूर्वे मूर्ध्मा यस्यान् उपगता देशिका मुक्तिमापुः सोऽयं रामानुजमुनिरपि स्वीयमुक्तिं करस्तां यत्सम्बन्धादमनुतः कथं वर्ण्यते कूरनाथः इति पञ्चस्तव्यां श्रीस्तवः समाप्तः अस्मद्गुरुभ्यो नमः